श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता महात्म्यं। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमा विष्णोः पदमाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति पापानि पूर्वजन्मकृतानि च। ॐ मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सत्कृद्गीताम्बसि स्नानं संसारमलनाशनम्। ॐ गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मविनिसृता। ॐ भारतामृतसर्वस्वं विष्णोर्वत्तद्विनिसृतं। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। ॐ सर्वोपनिषदो दोग्धा गोपालनन्दनः पार्थो वच्चः सुधीर्भोक्ता दुर्गं गीतामृतं महत्। ॐ एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा।